पुराणान्विदाः वेदान्ता अभिमन्त्रतन्त्रदयिताः स्मृतेनाङ्गणाः काव्यालङ्कृतिनीतिनाटकगणाः ज्ञानाविदाः श्रीविष्णोर्गुणनामकीर्तनगणाः कुर्वन्तु नो मङ्गलम् गोदावरी नर्मदा कृष्णा भीमवती विमलपुत्रयोः श्रीकण्टकी गोमती कावेरी कपिलात्रयागविनुतः नेत्रावती इत्यादयोः नद्यः श्रीहरिपादपङ्कजभवाः कुर्वन्तु नो मङ्गलम् ज्ञानिनवग्रहाष्टकराः नक्षत्राणि सयोदतास्तदितयः तद्देवतास्तद्गणाः साक्षादवः सदैव दिवसाः यास्तदारात्रयः वेष्टावरजङ्गमां प्रतिदिनं कुर्वन्तु नो मङ्गलम् शुभमुहूर्ते सावधान सुलग्नः सावधान श्रीलक्ष्मीनारायण ध्यान सावधान ಹಚ್ಚಿದಾಗ ಹಚ್ಚಿದಾಗಿದೆ ಹಾರ ಹಾಕಿದೆ ಹಾಕೊಂಡಿದ್ದಾಗ ಹಚ್ಚಿದೆ ಅದ ಕೊಡಿಸಿ ಹಾಕಿಸಿ ಇದು ಆಶೀರ್ವಾದ ಮಾಡಿ ಪ್ರಸಾದ ಕೊಡ್ರಿ. ಅದೇ ಗಂಗಾಭಿಷೇಕ ಮಾಡ್ತೀವಿ. ಆಯ್ತು.